अस्मत्श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं तेकांसि सुहितां कुर्वे तर्कसङ्ग्रहलेपिकाम्। अद्य चिन्तनावसरः विधिवाद। विधिः किं भवति, कथं भवति, कुत्र कथं प्रयुज्यते इति तदेव उच्यते। विधिः विधिः इत्युक्ते कः अर्थः भवति? विधानम् एतैः क्रियते इति विधिः इति उच्यते। एतैः इत्युक्ते केते इत्युक्ते लिङ्ग लोट् वेदे लेट् ये प्रत्ययाः तव्यत् अनियर् प्रत्ययाः वर्तन्ते खलु, ते विधिशब्देन उच्यन्ते खलु। विधिलिङ्ग् इति, विधिलोट् इति, विधिलेट् इति उच्यते खलु। ते सर्वे विधिशब्दकाः। प्रवृत्तिप्रयोजकज्ञानवत्वमेव तत्र विधित्वम् इति उच्यते। विधिः इत्युक्ते तत् प्रतिपादकः लिङ्गादिर्वा तत्प्रतिपादकः इत्युक्ते किं भवति? विधिं यः प्रतिपादयति तत्र तत्प्रतिपादकः लिङ्गादिः किं भवति? लिङ् आदिः इत्युक्ते लिङ् प्रत्ययः दशलकारेषु वर्तते खलु। लोट् लिङ् लट् लिट् लिङ् लुङ् सर्वं वर्तते खलु। तत् लिङ्गादयः इत्युक्ते लिङ्गादिः इत्युक्ते लिङ् प्रत्ययः विधिलिङ् लोट् विधिलोट् वेदे लेट् तव्यत् अनियर् प्रत्ययाः इति। कृति असाध्ये प्रवृत्ति अदर्शनात् कृतिसाध्यताज्ञानं प्रवर्तकम्। यदि कृतिः इत्युक्ते तदेव उक्तम् अत्र, प्रयत्नजनकचिकीर्षाजनकज्ञानविषयः विधिः। ज्ञानविषयः विधिः। कीदृशः ज्ञानविषयः? चिकीर्षाजनकः। यदि ज्ञानम् अस्माकम् अस्ति चेदेव, तद्विषये ज्ञानम् अस्ति चेदेव तत् कर्तुम् अस्माकम् इच्छा भवति। यदि पाकं कर्तुमेव नागच्छति, पाकं कर्तुम् इच्छा भवति वा? न भवति। यस्मिन् विषये ज्ञानं भवति तेन इच्छा जन्यते। इच्छया तत्र प्रयत्नमित्युक्ते कृतिः जायते। यदि अस्माकं कर्तुं शक्यते चेत् कृतिसाध्यमत्वं, तत्र मत्कृतिसाध्यता वर्तते चेदेव, यदि अहं पठितुं शक्नोमि, अहं पाकं कर्तुं शक्नोमि, अहं किञ्चित् कार्यं कर्तुं शक्नोमि इति तस्य कार्यस्य ज्ञानमपि कर्तुं शक्नोमि इति ज्ञानमपि यदा मयि वर्तते तदेव खलु तत्र मम कार्यं कर्तुम् इच्छा वर्तते। यदि मम किञ्चित् नास्ति तस्मिन् विषये इच्छा कथं भवति? न भवति खलु। यदि इच्छा नास्ति चेत् प्रवृत्तिरपि न जायते। तदेव उच्यते कृति असाध्य। यदि अस्माकं कृति असाध्यं, तत् कृति कर्तुमेव न शक्यते, तत्र प्रवृत्तिः भवति वा? न भवति। यदा आचार्यैः उक्तं चन्द्रमण्डलम् आनय इति कश्चित् वदति चेत् तदा शार्दूलम् आनय इति कश्चित् वदति चेत् अस्माकं तत्र प्रवृत्तिः भवति वा? शार्दूलपर्यन्तं वयं गन्तुं शक्नुमः वा? पुनः जीवितेन आगन्तुं शक्नुमः वा? न भवति खलु। तत्र चन्द्रमण्डलं यद्यपि तत्र कृतिसाध्यता एव नास्ति। अतः कृति असाध्ये प्रवृत्तिः अदर्शनात् तत्र प्रवृत्तिरेव न भवति तत्र। अतः कृतिसाध्यता ज्ञानं प्रवर्तकम्। प्रवृत्तिं प्रति कारणं किं भवति? कृतिसाध्यता ज्ञानमेव प्रवृत्तिं प्रति कारणं भवति। न च विषपक्षमादौ प्रवृत्तिप्रसङ्गः। तदा यदि कृतिसाध्यत्वम् अस्ति चेत् प्रवृत्तिः भवति इति भवता उक्तम्। यदि कस्यापि बुभुक्षा अस्ति, अग्रे भोजनमपि अस्ति, तस्य कृतिसाध्यता वर्तते। भोजनं कर्तुं तु स शक्यते, किन्तु तत् विषकरितम् अस्ति भोजनं। तत्र विषभक्षणादौ तस्य प्रवृत्तिः भवति वा? यदि कृतिसाध्यता एव प्रवृत्तिकारणं भवति चेत् विषभक्षणादौ अपि प्रवृत्तिप्रसङ्गः स्यात्। एवमेव खलु, कर्तुं भोजनं कर्तुं शक्यते खलु। अतः विषभक्षणादौ प्रवृत्तिप्रसङ्गः। तदा उच्यते इष्टसाधनतालिङ्गकृतिसाध्यता ज्ञानस्य
काम्यस्थले नित्यनैमित्तिकस्थले च एतावत् परिमाणम् इष्टसाधनता लिङ्गकृतिसाध्यता ज्ञानं तत्र अपेक्षते तत्र अस्माकम् इष्टसाधनता अपि अपेक्षते इष्टसाधनता इत्युक्ते यदि किञ्चित् कर्म कुर्मः मानवानां स्थितिः एवमेव अस्ति यत्किञ्चिदपि फलम् अपेक्ष्य एव कार्यं क्रियते यदि फलं नास्ति चेत् कार्यमेव प्रवृत्तिरेव न स्यात् तदेव खलु अस्माकं सर्वेषाम् एवं भवति किमपि फलं न वाञ्छामि किन्तु कर्म करोमि इति केचन महात्मानः वर्तन्ते अन्यथा प्रवृत्तिः कथं भवति फलम् अपेक्ष्य एव भवति अतः इष्टसाधनता यदि अस्माकम् इष्टं साध्यते इति वर्तते कृतिसाध्यज्ञानमपि अस्माकं वर्तते कृति साधयितुं शक्नुमः इति ज्ञानमपि वर्तते तदेव खलु तत्र प्रवृत्तिः भवति एवमेव इष्टसाधनता अपि प्रवृत्तौ कारणं भवति कृतिसाध्यता अपि कारणं भवति यद्यपि कृतिसाध्यता अपि यदा अत्र उदाहरणं दृष्टमासीत् विषभक्षणात् विषभक्षणम् अस्ति बुभुक्षा अस्ति तस्य कृतिसाध्यता वर्तते भोजनं कर्तुं शक्यते भोजनेन तस्य तृप्तिः भवति बुभुक्षा शान्यते इति इष्टसाधनता अपि फलमपि अत्र वर्तते किन्तु तत्र प्रवृत्तिः अस्ति वा इत्युक्ते तत्रापि प्रवृत्तिः नास्ति कथं केन कारणेन विषभक्षणं न कोऽपि कर्तुं शक्यते खलु तस्य हानिः भवेत् इति जानाति तस्य ज्ञानं वर्तते तस्य यत्र कृतिसाध्यता अपि वर्तते इष्टसाधनता अपि वर्तते तत्र किं वदामः इत्युक्ते बलवत् अनिष्ट अननुबन्धित्वम् इत्यपि तत्र वर्तते अनिष्टं तत्र किञ्चिदपि न स्यात् अस्माकम् इष्टमेव स्यात् कुत्रापि किञ्चिदपि अनिष्टं न स्यात् इति बलवत् अनिष्ट अननुबन्धित्वमपि तत्र अपेक्षते अतः प्रवृत्त्यर्थम् अस्माकं किं किं वर्तते कृतिसाध्यता अपेक्षते कृतिसाध्यता अनन्तरम् अस्माकं किम् अपेक्षते इष्टसाधनता अपि अपेक्षते तदनन्तरं बलवत् अनिष्ट अननुबन्धिता अपि अपेक्षते तदा इष्टसाधनता लिङ्गकृतिसाध्यता ज्ञानस्य काम्यस्थले यदि कामाः भवन्ति काम्यकर्माः इति नित्यकर्माः इति नैमित्तिककर्माः इति वर्तते नैमित्तिककर्माणि वर्तन्ते खलु कर्माणि एवं वर्तन्ते नित्यकर्म इत्युक्ते नित्यकर्म नैमित्तिककर्म अथ च काम्यकर्म किं भवति किञ्चित् कामयमानाः वयं कर्म कुर्वन्ति एतत् कृतवन्तः चेत् एतत् कार्यं वयं कुर्मः चेत् एतत् फलम् अस्माकं लभते इति उच्यते चेत् तत् कर्म वयं कुर्मः तद् काम्यकर्म इति उच्यते एतत् कुर्मः चेत् एतत् भवति एतत् कुर्मः चेत् एतत् भवति यदा वयं बालानामपि वदामः खलु एतत् यदि भवान् कुर्यात् तदा एतत् भवति एतत् लभ्यते इति चेत् ते कर्म कुर्वन्ति मनुष्याणां स्वभावः एवमेव अस्ति काम्यस्थले यदा इष्टसाधनता कृतिसाध्यमत्वं कृतिसाध्यता अपि वर्तते तदैव नित्यनैमित्तिकस्थले च नित्यनैमित्तिकस्थलं नित्यकर्मणि वर्तन्ते काम्यकर्म फलमादाय फलम् इति चिन्त्य कुर्वन्ति यदि नित्यकर्म नैमित्तिककर्म इति वर्तते ते कर्माणि कथं प्रवर्तते तत्र प्रवृत्तिः कथं भवति इत्युक्ते नित्यनैमित्तिकयोः स्वल्पः अन्तरः वर्तते यत् नियतकाले क्रियमाणः नित्यकर्म भवति नियतकालं विना यदा कदाचित् आगच्छति खलु तादृशः निमित्तम् आदाय आगच्छति तत् नैमित्तिककर्म भवति नित्यकर्ममपि नैमित्तिकमेव भवति निमित्तम् उद्दिश्य एव भवति किन्तु तत्र नियतकालं वर्तते यदा सूर्योदये सन्ध्यावन्दनं कुर्यात् सूर्यास्तमये सन्ध्यावन्दनं कुर्यात् मध्याह्नकाले माध्याह्निकं कुर्यात् तत्र समयं किञ्चित् नियतसमयम् अपेक्षते एकादश्याम् उपवासं कुर्यात् तत्रापि अस्माकम् अपेक्षा अस्ति
किम् अस्ति भगवान् प्रीणाति तेन अस्माकं वाञ्छितं सम्पूर्णं भवति मोक्षः लभ्यते इत्यादिकम् अस्माकम् अस्ति एव फलम् अस्ति एव किन्तु सन्ध्यावन्दनादिक्रिया वर्तन्ते खलु तत् कुर्यात् जपं कुर्यात् एतत् सर्वमपि नित्यकर्म इत्युक्ते निमित्तसमये एव किन्तु नित्यम् इत्युक्ते किञ्चित् नियतकाले तत् एकदिने इति नास्ति पक्षे अपि भवति मासे अपि भवति संवत्सरे अपि भवति प्रति अमायां पितॄणां तर्पणे कुर्यात् इति उच्यते खलु तत् मासे एकवारम् आगच्छति एकादश उपवासः मासे द्विवारमेव आगच्छति किन्तु नियतकाले आगच्छति तदेव श्राद्धं वर्षे एककालमेव आगच्छति एतत् सर्वं नियतकाले करणीयं कर्म बोधयति ते सर्वमपि किं भवति नित्यकर्म तदा नैमित्तिककर्म इत्युक्ते निमित्तम् उद्दिश्य क्रियते तत्र नियतकालं किञ्चिदपि न वर्तते यदा कदापि सम्भवितुं शक्यते मनुष्याणां जन्म यदा कदापि सम्भवति पुत्राणां जन्म भवति जन्मकार्याणां किञ्चित् कर्म तत्र कार्यं करणं भवति जातककर्मादिकं करणं भवति तदा मनुष्याणां मृतिरपि स्यात् प्रेतकर्माण्यपि करणं स्यात् तद् इदानीमेव कुर्यात् इति नियतकालं वर्तते एव प्रतिमासम् आगच्छति प्रतिवर्षम् आगच्छति इति नियतकालं तु नास्ति खलु यदा कदापि सम्भवति पुत्रजननं वा भवेत् या पितर्मरणं वा सम्भवेत् या ग्रहणं वा सूर्यचन्द्रयोः ग्रहणं वा सम्भवेत् यद्यपि अमावास्या पौर्णमस्यामेव सूर्यचन्द्रग्रहणं भवति इति उक्तं चेदपि अस्यां पौर्णमस्यामेव एकमासपौर्णमस्यामेव एकसंवत्सरपौर्णमस्याम् अमायामेव भवति इति नियतकालं वर्तते वा इत्युक्ते नास्ति तत् यदा कदापि सम्भवति ते सर्वे अपि नैमित्तिककार्याणि इति उच्यन्ते ते तानि सर्वाणि नैमित्तिककर्माणि अतः नित्यनैमित्तिकस्थले च तत्र प्रवृत्तिः कथं स्यात् काम्यस्थले प्रवृत्तिः इष्टसाधनता अस्ति कृतिसाध्यता अस्ति अतः प्रवृत्तिः स्यात् इति वक्तुं शक्यते किन्तु नित्यनैमित्तिकस्थले यदा सन्ध्यावन्दनादिकार्येण गायत्र्यादिजपेन तदेव यदा श्राद्धादिकार्येण एतत् कर्म कुर्मः चेत् किञ्चित् फलं लभते वा अस्माकम् इष्टसाधनता अस्ति वा इति चेत् नास्ति किञ्चिदपि पुण्यम् अस्माकं तेन न लभ्यते पुरुषः न लभते किञ्चिदपि फलं तेन अतः तत्र प्रवृत्तिः कथं भवति इत्युक्ते विहितकालजीवित्वनिमित्तकज्ञानजन्यत्वस्यैव प्रवर्तकत्वात् विहितकाले अहं यदि जीवामि चेदेव खलु तत् कर्म कर्तुं शक्नोमि अतः विहितकालजीवित्वमेव तत् तदा किं मत्कृते साध्य यदि ज्योतिष्ठोमयागः यदा स्वर्गकामः ज्योतिष्ठोमयागं कुर्यात् इति उक्तं चेत् तत्र किं भवति काम्यकर्म भवति तत्र मत्कृतिसाध्यः मदिष्टसाधनत्वात् इति कार्यमेव तत्र पक्षकं भवति ज्योतिष्ठोमयागः कार्यं पक्षः भवति किन्तु नित्यनैमित्तिककर्मे पुरुषपक्षकम् अनुमानं भवति आत्मपक्षकत्वं तत्र वर्तते अहम् एतत्कालीन मत्कृतिसाध्यसन्ध्यावन्दकः विहितकालशुचिजीवित्वात् इति अनुमानं तत्र वर्तते तदेव ग्रहणादिनैमित्तिककालेषु एवं चिन्तयामः अहम् एतद्ग्रहणकालीन स्नानकर्ता निमित्तवत्वात् इति वदामः तत्र तदा एव अस्माकं प्रवृत्तिः एवं भवति यदा अहं जीवामि एतत् करणीयं कुर्मि तदेव एतत् शुचि इदानीं अहं यद्यपि सः शुचिः नास्ति चेत् यः स्वपिति चेत् एतत् कर्म कर्तुं शक्यते वा इति चेत् न भवति तत्र शुचित्वमपि अपेक्षते खलु एवं वर्तते चेत् तत्र किम् अनुगमः किं न च अनुगमः किञ्चित् वक्तुं शक्यते वा काम्यस्थले एकम् अत्र किं वक्तुं शक्यते इत्युक्ते स्वविशेषणवत्ता प्रतिसन्धानजन्यत्वस्य अनुगतत्वादि गुरुव्रतं गुरु इत्युक्ते
तत्र गुरवः प्राभाकरणं मतमेव अत्र उच्यते। तेषां प्रतिज्ञा किं भवति? स्वविशेषणवत्ता प्रतिसन्धानजन्यत्वस्य अनुगतत्वात्। कीदृशं कृतिं साध्यज्ञानं कारणं भवति एतेषु प्रवृत्ति तदा इत्युक्ते तदा एवं भवति। न च अनुगमः इत्युक्ते स्वविशेषणवत्ता प्रतिसन्धानजन्यत्व कृतिसाधनज्ञानस्य अनुगतत्वात् इति भवति। तत्र त्रिविधेषु एकः अनुगमः धर्मः। काम्यकर्मेषु, निमित्तकर्मेषु, नैमित्तिककर्मेषु च। प्रतिसन्धानम् इत्युक्ते ज्ञानं, स्व इत्युक्ते पुरुषः, स्वविशेषणवत्ता यदा प्रथमकार्ये यदि काम्यकारणस्तरे वदामः, यागे परम्परासम्बन्धेन कामनाविषयत्वं स्वर्गे वर्तते। यागः मदीयकामनावान् इति वक्तुं शक्यते। यदि नित्यकर्मे स्व इत्युक्ते पुरुषः विशेषणवत्ता अहं विहितकालशुचिजीवी इति भवति। यदि नैमित्तिककर्मणि वदामः स्वविशेषणवत्ता अहं निमित्तकालीनः, तदा तत्र शुचिजीवित्वं विहितकालशुचिजीवी अहं निमित्तकालीन विशेषणवत्ता तत्र वर्तते। स्नानकर्ता एवं वर्तते खलु। अतः एवम् अनुगमः धर्मः त्रयेषु स्थलेषु कृतिसाध्यता एव वर्तते। तदेव कृतिसाध्यता इति वयं स्वीकर्तुं शक्नुमः। प्रवृत्तित्वावच्छिन्न कार्यता निरूपित कारणता स्वविशेषणवत्ता प्रतिसन्धानजन्य कृतिसाध्यतावच्छिन्न प्रवृत्तिजनक चिकीर्षाजनक ज्ञानविषयः इति प्रभाकरणमतं तत्र वर्तते। तदा गुरुव्रतं तन्न लाघवेन यदि लघुरूपेण वदामः चेत् कृतिसाध्य इष्टसाधनता ज्ञानस्यैव तत्र चिकीर्षाद्वारा प्रयत्नजनकत्वात्। चिकीर्षा इत्युक्ते कर्तुम् इच्छा आत्मनि इच्छा जायते खलु। कृतिसाध्य इष्टसाधनता ज्ञानं, कृतिसाध्यता ज्ञानमपि अपेक्षते, इष्टसाधनता तेन भवति इति ज्ञानमपि, तेन चिकीर्षा कर्तुम् इच्छा भवति, तेन प्रयत्नजनकत्वात् कृतिमान् भवति। न च नित्य इष्टासाधनत्व अभावात् अप्रवृत्तिप्रसङ्गः। नित्य इष्टसाधनत्वाभावात्, नित्यकर्मणि इष्टसाधनत्वाभावः किमपि नास्ति खलु। तत्र प्रवृत्तिः कथं स्यात् इत्युक्ते तत्र अनुगमः किं? तत्र तु फलमेव नास्ति। यदि फलमेव एवं वदामः वयं, तदा तत्र नित्यनैमित्तिककर्मसु फलं न दृश्यते खलु। इत्युक्ते तत्रापि प्रत्यवायपरिहारस्य पापक्षयफलत्वस्य च कल्पना। तत्र किं वदामः वयं? प्रत्यवायपरिहारं। तत्र यद्यपि करणेन पुण्यं न लभते, अकरणेन पापं च लभते। तत् पापः न स्यात्, तस्य प्रागभावस्य परिरक्षणं। पापः कदापि अस्माकं न स्यात् इति पापाभावस्य परिरक्षणार्थं, प्रागभावस्य परिरक्षणार्थम् अस्माकं पापक्षयफलत्वस्य च कल्पनात्। तदेव अस्माकं काम्यकर्म भवतु, तदपि काम्यमेव खलु, पापं न स्यात् इत्यपि। तस्मात् कृतिसाध्य इष्टसाधनत्वमेव लिङ्गाद्यर्थः। अतः किं सिद्धम् एतावत्पर्यन्तं? तस्मात् कृतिसाध्य इष्टसाधनत्वम् एव, इष्टसाधनत्वं कृतिसाध्यत्वं वर्तते चेत् तदेव लिङ्गादि विधिलिङ्गप्रत्ययान विधिप्रत्ययान अर्थः इति। ननु ज्योतिष्टोमेन स्वर्गकामः यजेत इत्यत्र लिङ्गा स्वर्गसाधनकार्यं प्रतीयते। ज्योतिष्टोमेन स्वर्गकामः यजेत इति वाक्यमस्ति। स्वर्गकामः ज्योतिष्टोमयागं, ज्योतिष्टोमनामकयागं करोतु यजेत इति। तत्र लिङ्ग वर्तते खलु, यजेत यजदतो। लिङ्गा स्वर्गसाधनकार्यं प्रतीयते, स्वर्गसाधनकार्यमेव तत्र प्रतीयते। यागस्य आसुदिनासिनः कालान्तरभावि स्वर्गसाधनत्वायोग्यात् योग्यं स्थायी कार्यम् अपूर्वम् एव लिङ्गार्थः। अत्र लिङ्गः अर्थः किं भवति? यागस्य आसुविनाशिनः, यागम् इदानीं भवति, यागः नश्यति, यागध्वंसः भवति। ध्वंसः तु सर्वत्र सदा वर्तते, ध्वंसस्य तु नाशः नास्ति।
यागः इदानीं नश्यते, यागध्वंसः इदानीं वर्तते। तदा कालान्ते स्वर्गः इदानीं प्राप्यते वा इत्युक्ते कदा प्राप्यते स्वर्गः सः कदा प्राप्यते इति न कोऽपि वक्तुं शक्यते। तदा कालान्तरभावी कस्मिंश्चिदपि काले स्वर्गसाधनत्वम्। इदानीं तु अयोगात् कार्यकारिण्योः इदानीं सम्बन्धः न भवति। यतः यदि यागः कारणं स्वर्गः कार्यं चेत् कार्यकारणभावः तत्र न सम्पद्यते खलु। कालान्तरभावि स्वर्गसाधनत्वं तत्र वर्तते। तत् अयोगात् इदानीं न सम्भवति। अतः किं कुर्वन्ति, योग्यं स्थायि कार्यम्, इदानीं स्थायि कार्यं तद् योग्यं किञ्चित् अपूर्वम् इति कल्प्यते। अपूर्वं यागेन अपूर्वम् उत्पद्यते, तद् अपूर्वं यावत्पर्यन्तं तावत्पर्यन्तं तिष्ठति, यावत्पर्यन्तं तस्य स्वर्गः न सिद्ध्यति, तदेव अपूर्वं। तत् अपूर्वमेव लिङ्गः अर्धः, अर्धः लिङ्गर्धः, तद् अपूर्वमेव भवति इति गुरूणां पक्षः। कार्यं कृतिसाध्यं, कृतेः सविषयत्वात्, कृतिः सविषयत्वातः कार्यं कृतिसाध्यमेव भवति खलु। अतः विषयाकाङ्क्षायां सविषयत्वात्, विषय आकाङ्क्षायां किं कुर्वन्ति, तत्र विषयाकाङ्क्षायां यागः विषयत्वेन अन्वेति। यागः विषयत्वेन अन्वितस्य इत्युक्ते अन्वेति तस्य कार्यम् इति। कस्य कार्यम् इत्युक्ते तस्य कार्यं, यः यागं करोति कस्य कार्यम् इति नियोज्य आकाङ्क्षायां स्वर्गकामपदं नियोज्य, स्वर्गकामपदमपि तत्र नियोज्य परतया अन्वेति, नियोज्य परतया अन्वितकार्यबोध्यः, तद् तेन अन्वितः कार्यम् इदानीं बोध्यः नियोज्यः अत्र नियोजयति। तेन किं लभ्यते अस्माकं, ज्योतिष्ठोमनामक यागविषयकं स्वर्गकामस्य कार्यम् इति तत्र वाक्यं लभ्यते इति। तेन ज्योतिष्ठोमनामक यागविषयकं स्वर्गकामस्य कार्यं लभ्यते। यदि भवतु वैदिक अलिङ्गत्वात् एतत् वैदिकविषये उक्तम् आसीत्, स्वर्गकामः ज्योतिष्ठोमेन स्वर्गकामः यजेत। वैदिकलिङ्गं नास्ति, लौकिकलिङ्ग वर्तते, तत्र लिङ्गत्वं, तत्र लौकिक वैदिक अलिङ्गत्वात् इत्युक्ते लौकिकलिङ्गत्वं तत्र वर्तते। तत्र यावज्जीवम् अग्निहोत्रं जुहुयात्, यावज्जीवम् अग्निहोत्रं तत्र कर्मक्रिया प्रतिनित्यम् अग्निहोत्रं जुहुयात् इति नित्यवाक्ये। नित्यवाक्ये इत्युक्ते तत्र नियतसमयः प्रातःकाले सायङ्काले इति वर्तते खलु। तत्र नित्यवाक्ये सति अपूर्वमेव वाच्यं कल्प्यते। अत्र किं क्रियते इत्युक्ते अत्रापि नित्यवाक्येन पण्डापूर्वम् इत्युक्ते पापनाशपूर्वम् अपूर्वम् एव तत्रापि कल्प्यते इति। यदि आरोग्यकामः भेषजपानं कुर्यात् इत्यादौ लौकिकलिङ्गार्धे लक्षणेति चेत् न, वैदिक तदेव अत्र आरोग्यकामः भेषजपानं कुर्यात् इत्युक्ते तत्र वैदिककार्यं किमपि नास्ति, लौकिकविषयमेव अस्ति इत्यादौ लौकिकलिङ्गार्धे लौकिकलिङ्प्रत्ययस्य अर्थे लक्षणा भवति वा इति चेत् न इति वदन्ति। आतुरस्य अपि आरोग्यतानिश्चयाभावेन साधनतया प्रतीत्यनन्तरं निर्वाहार्थम् अवान्तरव्यापारतया अपूर्वस्य कल्पनात्। अत्र आतुरस्यापि आरोग्यतानिश्चयाभावेन इति वर्तते। सर्वत्र तत्र अन्य पुस्तकेषु किं वर्तते इत्युक्ते यागस्यापि अयोग्यतानिश्चयाभावेन साधनतया इति। यागस्यापि ज्योतिष्ठोमयागस्य विषये याने तत्र यागस्यापि तत्र किम् उच्यते, यागस्यापि अयोग्यतानिश्चयाभावेन तत्र सन्देहः भवति, शङ्का वर्तते। आरोग्यकामः भेषजपानं कुर्यात् इत्यादौ लौकिकलिङ्गं क्रियाकार्ये लक्षणा इति तेषाम् उक्तम् आसीत् इति चेत् न, यतः यागस्यापि अयोग्यतानिश्चयाभावेन
अयोग्यता वर्तते वा न वा संशयरूपेण खलु वर्तते। संशयः इत्युक्ते निश्चयाभावः वर्तते, किन्तु अनिश्चयः अपि नास्ति तत्र। अतः निश्चयाभावेन साधनतया प्रतीत्यानन्तरं तत् साध्य नित्यं वा अनित्यं वा भवति वा न वा इति तदनन्तरमेव निर्वाहार्थम् अवान्तरव्यापारतया, तत्र अवान्तरव्यापारतया किञ्चित् कल्पनीयं भवति। अतः लिङ्गर्थं तत्र अपूर्वम् इति तत्रापि कल्प्यते इति। क्रियाकार्ये धात्वर्थरूपक्रिया तस्याः कार्यं भवति, कृतिसाध्यतया अवच्छिन्ने भवति। कृतिसाध्यतावच्छिन्नक्रिया धातुरूप, कृतिसाध्यतावच्छिन्न अर्धः धातुरूपक्रिया तस्याः कार्यमपि वर्तते। तद् लिङ् अर्थः लिङ् धातु, तदनन्तरं वर्तते खलु आख्यातार्थः, तस्यापि एवं भवति। भाट्टमते कृतिसाध्यतारूपकार्यतामेव लिङ्गार्थं प्रतिपद्यते। अतः तेषां मते कृतिसाध्यत्वमेव विधि, भाटानां मते कृतिसाध्यत्वं विधिरूपेण स्वीक्रियते। प्राभाकराणां मते तु किं वदन्ति, वेदादिविहित क्रियाप्राप्त पुण्यमेव विधिः लिङ्गार्थं बोधयति, अर्थात् विधिः इति प्रतिपाद्यते, पुण्यात्मक अपूर्वम् एव। अतः तेषां मते विधिः कः भवति, अपूर्वः एव भवति। अपूर्वः कथम् उत्पद्यते, यदि लौकिकवाक्यस्थले येन कर्मणा यत् फलं जायते तत्फलमेव खलु कार्यं भवति। भेषजपानं कर्तव्यम्, आरोग्यकामसमवेत भेषजपानविषयिणी कृतिः भवति। तत् साध्यं पाने सति किं भवति, गल अधस्थानेषु अन्तरदेश अवच्छेदेन औषधस्य संयोगरूपः फलं तत्र सिद्ध्यति, तदेव कृतिसाध्यत्वम् इति उच्यते। मुख्यविशेषकं फलं भवति, सर्वेपि साब्धबोधः कार्यविषयकः एव भवति। सिद्धवाक्ये साब्धबोधः न भवति। कार्यवाक्येषु मुख्यविशेष्यकः कः भवति, फलमेव भवति। तदेव अपरिष्कृतः पक्षः किं वदन्ति, मुख्यविशेष्यतायाः अपूर्वं भानम् इत्यपि ते वदन्ति। इदा क्वचित् अपूर्वं क्वचित् फलरूपं भवति, अतः लक्षणा स्वीकर्तव्या इति तेषां वादः। अपरिष्कृतः पक्षः तदेव वदति गुरवः अपि, प्राभाकराणां मते अपि तत् क्रियाजन्यकाले इति गुरुमतं। प्राभाकरमतं तत् खण्डनार्थम् एव यागस्यापि अयोग्यता निश्चयाभावेन साधनतया प्रतीत्यनन्तरं निर्वाहार्थम् अवान्तरव्यापारतया अपूर्वस्य अवान्तर तदा अपूर्वकल्पना इति उक्तं खलु, तदा आसुविनाशिनी यागं भवति। आसुविनाशिनी यागे अयोग्यता संशय सत्यपि तत्र संशयस्य स्वर्गसाधनत्व अविघटकत्वं वर्तते वा, स्वर्गं न भवेत् इति किञ्चित् वर्तते वा, संशयस्य अविघटकत्वं नास्ति। तत्र अविघटकत्वम् इत्युक्ते न विघटनं भवेत्, स्वर्गं न लभेत् इति लभ्यते वा इति चेत् न। अतः स्वर्गसाधनत्व अविघटकत्वात् एतावत् पर्यन्तं स्वर्गः न साध्यते इति निश्चयः तु नास्ति, संशयरूपमेव वर्तते। अतः स्वर्गसाधनत्व अविघटिकत्वात् यागे स्वर्गसाधनत्वबोधः निर्बाधः। यागे तु स्वर्गस्य यागध्वंसेनैव भवतु इति अपि केषाञ्चन वादः वर्तते। तदा यावत् पर्यन्तं संशयस्य निश्चयरूपेण निश्चयं न भवति, तत्र संशयमेव वर्तते, तत्र स्वर्गः न सिद्ध्यति इति वक्तुं शक्यते वा इत्युक्ते न शक्यते। अतः स्वर्गसाधनत्वबोधः तत्र निरबाधः वर्तते। एवं सति किं भवति, यागस्य चिरध्वस्तस्य, यागं तु कदापि कृतम् आसीत्, चिरध्वस्तस्य स्वर्गसम्पादकता निर्वाह्य अदृष्टम् अनुमातव्यं। तत्र अदृष्टमिति वदन्तु, तस्य पुण्यम् अस्ति, तस्य अदृष्टरूपेण या स्वर्गं भवति इति वदन्तु इति अदृष्टम् अनुमातव्यम्। अनुमानेन एवं वक्तव्यं भवति, न तु लिङ्गः लिङ्ग अपूर्वमेव लिङ्गार्थः इति न स्वीकरणीयम् इति। अदृष्टकल्पनया यागध्वंसः एव व्यापारः भवतु, अदृष्टमेव वक्तव्यं भवति तत्र इति वादः। कीर्तनादिना तदा उच्यते, कीर्तनादिना नासश्रुतेः न यागध्वंसः व्यापारः।
लोकव्युत्पत्तिबलात् क्रियायामेव कृतिसाध्य इष्टसाधनत्वं लिङ्गाबोध्यता इति लिङ्त्वेन रूपेण विध्यर्थत्वम् इत्युक्तम्। तदा कर्मनाशा जलस्पर्शात् करतोया विलङ्घनात् गण्डकी बाहुतरणात् धर्मं क्षरति कीर्तनात् इति श्लोकः। कीर्तनात् धर्मं क्षरति, धर्मस्य नाशः भवति इत्युक्तम्। न फलभाग् भवति। कीर्तनात् धर्मः क्षरति, न फलभाग् भवति इति कथनेपि धर्मस्य नाशश्रवणात् स्वर्गसाधनं धर्मः सिद्धः एव। धर्मस्य नाशः भवति इत्युक्ते स्वर्गसाधनधर्मः वर्तते एव खलु, धर्मः वर्तते, तदेव खलु तत्र तस्य नाशः स्यात् इति वक्तुं शक्यते। अतः यागध्वंसः तत्र सिद्धः, तेन यागध्वंसः अन्यथा सिद्धः भवति, स्वर्गसाधनधर्मः सिद्धः एव भवति, यागध्वंसः अन्यथा सिद्धः भवति। ध्वंसस्य व्यापारत्वे अविनाशित्वेन स्वर्गः स्यात्। ध्वंसस्य यदि व्यापारत्वं वदामः तस्य अविनाशित्वेन ध्वंसस्य नाशः कदापि नास्ति स्यात्, अतः अनाशित्वेन स्वर्गः स्यात्। तत्तत्कालादेः सहकारित्वे गौरवत्वम् इति तेषां मतम्। तदा एवमपि वदन्ति, लोकव्युत्पत्तिबलात् क्रियायामेव कृतिसाध्य इष्टसाधनत्वं लिङ्गाबोध्यते इति लिङ्क्तेन रूपेण विध्यर्थत्वम् इति। लौकिक लोकव्युत्पत्तिबलात् इत्युक्ते साधारणजनानां व्यवहारे, साधारणलोकानामपि व्युत्पत्तिबलात् इत्युक्ते शक्तिबलात्, शक्तिसम्बन्धः वर्तते खलु, तद्बलात् क्रियायाम् इत्युक्ते धात्वर्थे, धात्वर्थे कृतिसाध्यत्वं इष्टसाधनत्वं लिङ् प्रत्ययेन सार्धबोधः विषयः। तत्र लिङ्गबोधः कृतिविषयत्वं कृतिसाध्यत्वमपि बोधयति, इष्टसाधनत्वमपि तत्र वर्तते। तादृशशब्दबोधात् पादात् लिङ्त्वेन यज् धातोरुपरीते इति प्रत्ययः वर्तते खलु, तत् लिङ्त्वम् आख्यातत्वम् इति धर्मद्वयम्। एकः लिङ्त्वम्, अन्यत् आख्यातत्वं। लिङ्त्वेन किं बोध्यते? लिङ्त्वेन तु अस्माकं बोध्यते कृतिसाध्यत्वम् इष्टसाधनता इति बोध्यते। आख्यातत्वम् अपि वर्तते। लिङ् प्रत्ययावच्छिन्न लिङ् प्रत्ययः कृतिसाध्यत्वविशिष्टः इष्टसाधनात्मकविध्यर्थबोधकः अपि भवति। आख्यातरूपसामान्यधर्मावच्छिन्नः लिङ् प्रत्ययः कृत्यात्मकप्रयत्नबोधकः, कृतिबोधकः, प्रयत्नबोधकः। तादृशविध्यर्थवाचक अवच्छेदं भवति लिङ्त्वं, तदा अवच्छेदनं भवति, विध्यर्थवाचक अवच्छेदकं भवति। आख्यातसामान्ययत्नार्थकत्वे प्रमाणरूपेण उक्तं किमुक्तं? पचति पाकं करोति विवरणदर्शनात्। पचति पाकं करोति इत्यत्र विवरणदर्शनात् किं करोति इति प्रश्ने पचति इति उत्तरात् आख्यातस्य प्रयत्नार्थकत्वनिश्चयात् किं करोति इति प्रश्ने पचति इति उत्तरं लभ्यते। अतः आख्यातस्य प्रयत्नार्थत्वनिश्चयात्, आख्यातम् इत्युक्ते प्रयत्नार्थः, आख्यातस्य अर्थः प्रयत्नम् इति। तदा वदन्ति चेत् रथो गच्छति इत्यादौ अनुकूलव्यापारे लक्षणा इत्युक्ते, तदा रथो गच्छति इत्यादौ तत्र जीवः कोऽपि वर्तते, रथः एव खलु वर्तते, तत्र किं कुर्मः इत्युक्ते अनुकूलव्यापारे लक्षणं, न तु शक्तिः इति भावः। तत्र अनुकूलव्यापारे लक्षणा एव स्वीकर्तव्या, तत्र शक्तिः नास्ति। व्यापारे अनुकूलत्वकथनं नाम संसर्गेण व्यापारे गमनस्य अन्वयलाभार्थमेव, तथा च गमनानुकूलव्यापारवान् रथः इति तत्र बोधः भवति। देवदत्तः तण्डुलं पचति, देवदत्तेन पच्यते तण्डुलम् इति द्वयं कर्तरिप्रयोगं कर्मणिप्रयोगं वाक्यद्वयं वर्तते। इत्यादौ कर्तृकर्मणोः न आख्यातार्थत्वं, तत्र आख्यातार्थत्वं प्रयत्न आख्यातार्थत्वं वयं किम् उक्तवन्तः? प्रयत्नमित्येव खलु उक्तवन्तः। तत्र न आख्यातार्थकत्वम् इति, किन्तु तद्गत एकत्वादीनामेव इति उच्यते। तयोः आक्षेपादेव लाभः इति उच्यते। नैयाकरणाः किं वदन्ति? देवदत्तः तण्डुलं पचति इत्युक्ते कर्तरिप्रयोगं, कर्तरि एव खलु तत्र विशेष्य भवति, कर्ता एव खलु। देवदत्तेन तण्डुलः पचति इत्यत्र कर्मणि च शक्तिः वर्तते।
यदि कर्त्रादेः अनभिधत्ते देवदत्तपदोत्तरं तृतीयायाः तण्डुलपदस्य उत्तरं द्वितीयायास्य प्रयोगः भवति इति वैयाकरणानां वदति। ग्रन्थकारः किं वदति, कर्तृकर्मगत एकत्वादीनामेव आख्यातार्थत्वं बोध्यते। कर्तृकर्मणोः आख्यातवाच्यत्व अवच्छेदः भवति तत्र। अतः आख्यातार्थसंख्या अनन्वितार्थकस्यैव तृतीयान्तता अपि च द्वितीयान्ततायाः प्रयोजकत्वमेव तत्र वर्तते। आख्यातार्थस्य प्रयोजकत्वं द्वितीयान्तप्रयोगं द्वितीयान्तप्रयोजकम् इति प्रयोजकत्वमेव तत्र। तयोः कर्तृकर्मणोः आक्षेपादेव संख्यान्वित अर्थक प्रथमान्तपदत्वादेव लाभः बोधः जायते। इत्युक्तं कर्ता वा कर्म वा तत्र आख्यातार्थरूपेण न स्वीक्रियते, तद् उच्यते। प्रजयति इत्यादौ धातोरेव प्रकर्षे शक्तिः। तत्र प्रजहाति इत्यपि वर्तते, प्रजयति इत्यपि पुस्तकं। यदि अत्र प्रजयति इत्यादौ तथा जयशब्दमस्ति, तदैव हृशब्दमपि वर्तते। तत्र उपसर्गसमन्वितेन उपसर्गयुक्तपदस्य उपसर्गानन्तरं यत् धातुः वर्तते तस्य अर्थभेदः भवति। यः उपसर्गः वर्तते तद्विधानेन तस्य अर्थः अपि तत्र भिन्नः भवति। यदा उदाहरणार्थं यदा हृधातुं स्वीकुर्मः इत्युक्ते उपसर्गः वयं तत्र यदि वदामः आ उपसर्गः आहारः, दि उपसर्गः विहारः, सम् उपसर्गः संहारः, प्रा उपसर्गः प्रहारः, उपा उपसर्गः उपहारः, परि उपसर्गः परिहारः इति प्रत्येकपदस्य अर्थं भिन्नं भिन्नं भवति। आहारः, विहारः, संहारः, प्रहारः, उपहारः, परिहारः इति। अत्र अर्थभेदः धातुना वा अन्यदा उपसर्गाणां वा। हृधातोः एतानि अर्थानि लभ्यन्ते वा धातोः, अन्यदा तत्र अन्वित उपसर्गान्वितधातुः खलु, उपसर्गाणां प्रभावेन अर्थभेदः उत्पद्यते वा इति। तदा किं वदति इत्यादौ धातोरेव प्रकर्षे शक्तिः। तत्र उपसर्गाणां न किमपि शक्तिः, धातोः एव प्रकर्षे शक्तिः। अतः अत्र धातुना वा उपसर्गेण वा इति अस्माकं यद्यपि संशयः भवति, यदि वयं वदामः खलु धातुना एव अर्थभेदः चेत् सर्वभेदार्थः एकस्मिन् समये एव प्रतीयते खलु इति संशयं भवति अस्माकम्। अतः वदति न, धातोः एव प्रकर्षे शक्तिः। उपसर्गाणां द्योतकत्वमेव, किन्तु न शक्तिः। उपसर्गेषु शक्तिः नास्ति, केवलं द्योतकत्वमेव तत्र वर्तते इति तत्र उच्यते। एतावत्पर्यन्तं विधि आख्यात अर्थानां प्रयोगः कथं भवति इति अत्र उक्तं। तदनन्तरं मोक्षस्वरूपं निर्णीयते। पदार्थज्ञानस्य परमप्रयोजनं मोक्षः, तदा हि तदनन्तरं भवति। धन्यवादाः, नमस्कारः। सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।